अव्ययीभाव समास प्रकरणम अस्माभिः पठितम्। इदानीं तत्पुरुष समास प्रकरणम आरभ्यते। पूर्व पाठे अस्माभिः समासान्त प्रत्ययस्य केचन विशिष्ट नियमाः अधीताः। तत्र झयः इति सूत्रं, नपुंसकादन्यतरस्याम् इति सूत्रं, गिरेश्च सेनकस्य इत्यादीनि सूत्राणि अस्माभिः पठितानि। तेषां सूत्राणां किं कानि कानि उदाहरणानि इत्यपि अस्माभिः पठितम्। अद्य तत्पुरुष समास प्रकरणे सूत्रत्रयं वयं पठिष्यामः। अत्र प्रथमं सूत्रं भवति तत्पुरुषः, द्वितीयं सूत्रं द्विगुश्च, तृतीयं द्वितीयाश्रितातीत् इति सूत्रं। तत्सूत्रान्तर्गतं गम्यादीनाम् उपसंख्यानम् इति वार्तिकमपि अद्य अस्माभिः पठनीयम्। यथा अव्ययीभाव समासस्य आदौ अव्ययीभावः इति अधिकार सूत्रं पठितम्, तद्वत् अत्रापि तत्पुरुषः इति अधिकार सूत्रं पठितम्। अत्र मूले लिखितम् अधिकारो अयम्, अयम् योगः, अर्थात यह जो योग है, यह जो सूत्र है, अधिकारः, यह अधिकार है। अस्य अधिकारः कियत् पर्यन्तम्? तो प्राग बहुब्रीयेः इतः पूर्वम् इतः अग्रे अष्टाध्यायी क्रमरीत्या शेषो बहुब्रीयेः इति सूत्रम् अग्रे आगमिष्यति। ततः प्राक् तत्पुरुषाधिकारः प्रचलति। तत्पुरुषः इति संज्ञाधिकारः। इतः अग्रे किमपि सूत्रं, यत् सूत्रम् अग्रे आगमिष्यति, तेन सूत्रेण समास संज्ञया सहैव तत्पुरुष संज्ञा अपि भविष्यति। यथा द्वितीयाश्रितातीत् इति सूत्रम् अग्रे अस्ति, तेन सूत्रेण समास संज्ञा सहैव तस्य समुदायस्य तत्पुरुष संज्ञापि सहैव भविष्यति। समास संज्ञाया यथा फलं वर्तते तथैव तत्पुरुष संज्ञाया अपि किमपि फलं, बहूनि फलानि इति अग्रे आगमिष्यन्ति। इतः अग्रे पाणिनिना एकं सूत्रं लिखितं, द्विगुश्च, तत्पुरुषात् परं द्विगुश्च इति सूत्रम्। अस्य सूत्रस्य अर्थः द्विगुरपि तत्पुरुष संज्ञः स्यात्। द्विगु नामकः कश्चन समासः भवति, अग्रे तस्य विधानं। तो द्विगुरपि इत्युक्ते द्विगु समासः अपि तत्पुरुष संज्ञकः स्यात् इति सूत्रार्थः। अग्रे दीक्षितः लिखति, द्विगुश्च इति सूत्रस्य आवश्यकता अस्ति वा? अस्य सूत्रस्य खण्डनं करोति, प्रत्याख्यानं करोति इत्युक्ते अस्य सूत्रस्य आवश्यकता नास्ति। प्रत्याख्यानं भाष्यकारेण कृतं, तदेव उदाहरति भट्टोजी दीक्षितः अत्र। इदं सूत्रं त्यक्तुं शक्यम् इत्युक्ते अस्य सूत्रस्य आवश्यकता नास्ति। अर्थात् द्विगु समासस्य तत्पुरुष संज्ञाकरणार्थम् अस्य सूत्रस्य आवश्यकता नास्ति। इदं कार्यं प्रकारान्तरेण सिद्धं वर्तते। प्रकारान्तरेण इत्युक्ते कश्चन द्वितीयः अपि मार्गः वर्तते द्विगु समासस्य तत्पुरुष संज्ञाकरणार्थम्। सः मार्गः कः? तदा उच्यते संख्यापूर्वो द्विगुश्च इति पठित्वा। अग्रे एकं सूत्रं द्विगु समास प्रकरणे आगमिष्यति, संख्यापूर्वो द्विगुः। किं सूत्रमस्ति? इति सूत्रं वर्तते। संख्यापूर्वो द्विगुः इत्युक्ते संख्यापूर्वम् अस्ति चेत् तस्य द्विगु संज्ञा। तो तत्रैव किं करणीयं? संख्यापूर्वो द्विगुः इति सूत्रे एव चकारस्य निवेशः करणीयः, चकारस्य योजनं तत्र करणीयं। किमुक्तं मया? द्विगुश्च अत्र अस्य सूत्रस्य आवश्यकता नास्ति। यदि द्विगु समासस्य तत्पुरुष संज्ञा अपेक्षते चेत् तत्र अपरः कश्चन लघु मार्गः वर्तते। स च लघु मार्गः कीदृशः? तदा उच्यते संख्यापूर्वो द्विगुः इत्यत्र चकारस्य निवेशः करणीयः। दीक्षितः मूले पंक्तिं लिखति, संख्यापूर्वो द्विगुश्च इति पठित्वा चकारबलेन, अत्र यः चकारः अन्ते योजितः तस्य चकारबलेन संज्ञाद्वय समावेशस्य सुबचत्वात्, संज्ञाद्वयस्य समावेशः भविष्यति इति सुबचः वर्तते। सुबचत्वात् इत्युक्ते लघुमार्गत्वात्, अयमेव लघुमार्गः वर्तते। अस्तु, इत्युक्ते द्विगु समासस्य तत्पुरुष संज्ञा चकार बलेन अत्र भविष्यति।
कुत्र संख्यापूर्वो दिगुश्च तत्रैव चकारबलेन तस्य तत्पुरुष संज्ञा। तदा कोऽपि पूर्वपक्षी पृच्छति किं भो दिगुसमासस्य तत्पुरुष संज्ञायाः किमपि प्रयोजनम् अस्ति वा? यदि दिगु संज्ञा तु अस्ति एव तस्य, यदि दिगु संज्ञा एव स्यात् तत्पुरुष संज्ञा न स्यात् तो तत्र हानिः वा? तदा उत्तरपक्षी उत्तरयति आम् हानिः अस्ति, तत्पुरुष संज्ञायाः प्रयोजनम् अस्ति किञ्चित्। किं प्रयोजनं? समासान्तः प्रयोजनं। समासान्तः इत्युक्ते यस्य तत्पुरुष संज्ञा भवति तत्पुरुष संज्ञाम् आधृत्य तत्पुरुष संज्ञां मत्वा समासान्त विधि प्रवर्तते। इत्युक्ते समासान्त कार्यं भवति। यथा अव्ययीभावे अस्माभिः कृतं, यस्य अव्ययीभाव संज्ञा भवति तत्र टच् प्रत्ययः भवति, तत्र विविधानि सूत्राणि आगतानि सन्ति। तो यस्य तत्पुरुष संज्ञा तत्रापि समासान्त प्रत्ययः भविष्यति। समासान्त प्रत्यय तथा मूले लिखितं समासान्तः प्रयोजनं। कुत्र तादृशं प्रयोजनं? तदा उच्यते पंचराजं। पंचराजम् इति उदाहरणं दृश्यते वा? अत्र दिगुसमासः वर्तते। दिगुसमासः तत्पुरुष संज्ञकः अस्ति। अतः पंचराजम् इत्यत्र तत्पुरुष संज्ञां मत्वा समासान्त प्रत्ययोऽपि जातः। सिद्धि कथं भवति? लिखामि। यथा पंचराजम् अस्ति, विग्रह कथं? पंचानां किमस्ति? राजन् शब्दस्य षष्ठी विभक्तौ किं रूपं? राज्ञां। किं रूपं भो? राजानां न भवति। कथं न? किं भो राजन् शब्दस्य रूपाणि कथं भवन्ति? राज्ञाम् अथवा राजानां? राज्ञाम् इति भवति। तो पंचानां राज्ञां समाहारः। एवं वा? शुद्धमस्ति? लौकिक विग्रह वाक्यम अलौकिक विग्रह वाक्यम अग्रे किं लौकिकं वाक्यम अलौकिकम? पंचन आम राजन आम। अत्र दिगुसमासः भवति। शृणोतु, अत्र दिगुसमासः। यद्यपि दिगुसमासस्य प्रक्रिया अग्रे स्वतंत्र रूपेण आगमिष्यति, अत्र तु समासान्त विधेः प्रयोजन दर्शनावसरे इदम् उदाहरणम् अत्र दत्तं वर्तते। अतः भवन्तः श्रद्धया इदम् अवधारयन्तु। अत्र दिगुसमासः भवति। समासत्वात् प्रातिपदिक संज्ञा विभक्तेः लुक् पंचन राजन इति स्थितिः। अस्याम् अवस्थायां नकारस्य लोपः न लोपः प्रातिपदिकान्तस्य इत्यनेन तदा पंचराजन इति स्थितिः। कीदृशी? पंचराजन इत्यत्र दिगुसमास घटितस्य समुदायस्य तत्पुरुष संज्ञा अपि अस्ति। तत्पुरुष संज्ञा कारणात् अत्र एकं सूत्रं प्रवर्तते समासान्त प्रत्ययकरणाय। किं तत् सूत्रं? किं सूत्रमस्ति? वदतु। अत्रैव लिखितं वर्तते। राजाः सखिभ्यश्च राजन शब्दान्तात् अन शब्दान्तात् दिगु तत्पुरुष संज्ञकात् तत्पुरुष संज्ञका टच प्रत्ययः विधीयते। तत्पुरुष संज्ञां मत्वा अयं टच प्रत्ययः भवति। तो राजन शब्दात् टच प्रत्यये कृते टच प्रत्ययस्य अकार मात्रम् अवशिष्यते। इदानीं सावधाना भवन्तु। टच प्रत्ययः समासान्ता अव्ययीभावेपि आसीत्, तत्पुरुषेपि आगमिष्यति। अतः तत्पुरुष संज्ञां मत्वा अयं टच प्रत्ययः अत्र विहितः। टच प्रत्यय भवति न स्तध्यते इति सूत्रेण राजन घटितस्य अना
अनित्यस्य टेर् लोपः, तो अनित्यस्य लोपः भवति। तो पंचराज वर्ण सम्मेलने कृते पंचराज और सु स्थाने अमी पंचराजम इति रूपम सिद्ध्यति। तो पंचराजम इति शब्दस्य सिद्धि कदा, यदा टच प्रत्यय भवति तदैव। टच प्रत्ययः कदा, टच प्रत्ययः यदा द्विगु समासस्य तत्पुरुष संज्ञा अस्ति तदा एव टच प्रत्ययः। तो यदि द्विगु समासस्य तत्पुरुष संज्ञा न स्यात् तो पंचराजम इत्यत्र टच प्रत्ययः अपि न स्यात्, अस्य रूपस्य सिद्धिः अपि न स्यात्। अवगतम न वा? तो इति सूत्रद्वये यदासीत् यः विषयः सः अस्माभिः पठितः। इदानीम् अग्रे सरामः। इदानीं किं किं पठितं? तत्पुरुषः इत्यस्य अधिकारः शेषो बहुब्रीहि इति सूत्रात् प्रागेव अस्ति। अथ च द्विगुश्च इति सूत्रस्य आवश्यकता नास्ति। हाँ वदतु। न न न, हाँ अत्र लिंग व्यवस्था भिन्न रूपेण भवति। यतोहि अदन्तव्यै भावादेव नाभ्यै भावादुत्तम पंचम्याति प्रवर्तते। इदानीम् अव्यय भाव प्रकरणं समाप्तं। तत्पुरुषे का व्यवस्था वर्तते लिंग निर्धारणस्य? एकात्र सामान्य व्यवस्था अस्ति। परवल्लिंगम द्वन्द्व तत्पुरुषयोः। द्वन्द्व तत्पुरुषयोः इत्युक्ते द्वन्द्व समासे तत्पुरुष समासे च परवल्लिंगम भवति। परपदवत् लिंगम इत्युक्ते एकं पूर्वं पदम् अत्र भवति, उत्तरपदम् अत्र भवति। एवम् अस्ति यदि पूर्व पदे स्थितः शब्दः पुल्लिंगः किंतु उत्तरे पदे स्थितः शब्दः नपुंसकलिंगः, तर्हि उभयोः समासं कृत्वा अग्रे नपुंसकलिंगं भवति। यदि उत्तरपदे पुल्लिंगः तर्हि समासयुक्तस्य संपूर्णस्यापि पदस्य पुल्लिंगता। स्त्रीलिंगम् अस्ति चेत् तदा स्त्रीलिंगम्। अतः तत्पुरुष संज्ञा विषये परवल्लिंगं द्वन्द्व तत्पुरुषयोः। द्वन्द्व विषयेपि एषा एव व्यवस्था है। द्वन्द्व समासे तत्पुरुष समासे परपदवत् लिंगम भवति। कस्य लिंगम? समस्त पदस्य लिंगम। किंतु द्विगु समासे विशिष्टा इतोपि व्यवस्था वर्तते। तां व्यवस्थाम् अहं तत्रैव यदा द्विगु समासं पाठयामि तत्रैव ज्ञास्यामः। अस्तु अग्रे सरामः। अत्र एकं प्रसिद्धं सूत्रम्। द्वितीयाश्रितातीत पतित गतात्यस्त प्राप्तापन्नैः। सूत्रार्थः द्वितीयान्तम्, अत्र द्वितीयान्तं केवलम् इत्येव पठितम्। अत्र भवद्भिः योजनीयं चेत् द्वितीयान्तं समर्थ सुबन्तम्। अनेन बोधः स्पष्टतया भवति। द्वितीयान्तं समर्थ सुबन्तं केन सह समस्यते? अग्रे लिखितं वर्तते। श्रुतादि प्रकृतिकैः सुबन्तैः। अत्रापि समर्थ पदविधि इत्यस्य इति परिभाषा उपतिष्ठते। तेन श्रुतादि प्रकृतिकैः सुबन्तैः सह वा समस्यते। पुनः सावधानेन शृण्वन्तु। द्वितीयान्तं समर्थ सुबन्तं स्यात् एकम्, अथ च द्वितीयं भवेत् किं? श्रुतादि प्रकृतिकैः सुबन्त शब्दैः इत्युक्ते श्रुत शब्दः स्यात्। अत्र विच्छेदः करणीयः। श्रुत इत्यस्य परम् अतीत, पतित, गत, अत्यस्त और प्राप्त और आपन्न एतैः सुबन्तैः सह द्वितीयान्त समर्थ सुबन्तस्य समासः भवति। किम् अवगतं भो? द्वितीयान्तं समर्थ सुबन्तम् अत्र स्यात्। अत्र च श्रुत शब्दः स्यात्, अतीत शब्दः स्यात्, पतित शब्दः वा स्यात्, गत इति शब्दः वा स्यात्, अत्यस्त शब्दः स्यात्, प्राप्त शब्दः स्यात्, आपन्न शब्दः स्यात्। एतैः सप्तभिः समर्थ सुबन्तैः सह श्रुतादि प्रकृतिकैः इत्युक्ते श्रुतादि प्रकृतिकैः सप्तभिः समर्थ सुबन्तैः सह द्वितीयान्त समर्थ सुबन्तस्य समासः भवति। द्वितीयान्त समर्थ सुबन्तः तु यः कोऽपि भवेत्
तस्य प्रकृति नैव निर्धारिता, किंतु येन सह समासः भवति श्रित अतीत पतित गत त्यस्त अत्र प्रकृति निर्धारणं कृतम्। अर्थात द्वितीयान्तस्य समासः एभिः सप्तभिः सह भवति, नान्यैः सह अन्यैः सह समासः न भवति। अत्र तत्पुरुष मध्ये भवद्भिः दृष्टं प्रथमान्तस्य समासः केन सह भवति इति नैव उक्तम्। हाँ, द्वितीयान्तस्य समासः केन अथवा कै सह भवति इति स्पष्टतया निर्दिष्टम् अस्ति। प्रथमान्तस्य समासः अत्र नास्ति। प्राधान्येन प्रथमान्तस्य समासः बहुव्रीहि मध्ये भवति, कदा द्वन्द्वेपि भवति। तत्पुरुष मध्ये यत्र प्रथमान्तस्य समासः वर्तते तादृशः समासः एकदेशी समासः भवति, यस्य वर्णनम् अग्रे आगमिष्यति। तत्र किं द्वितीयान्तं समर्थं सुबन्तं केन सह समस्यते इति यत्र प्रामुख्येन दर्शितं। प्रथमं सूत्रम् एभिः सप्तभिः सह द्वितीयान्तस्य समासः भवति, अन्यैः सह न भवति। आगच्छतु, उदाहरणानि सन्ति। कृष्णं श्रितः, उदाहरणम् अत्र वर्तते वस्तुतः कृष्णश्रितः इति उदाहरणं। कृष्णश्रितः इत्यस्य लौकिकं विग्रहवाक्यम् आदौ लिखितं कृष्णं श्रितः इति लौकिक विग्रहे। अलौकिकं विग्रहवाक्यं किम्? हाँ, अलौकिकं विग्रहवाक्यं भविष्यति कृष्णं श्रितसु। इदानीं श्रित इत्यनेन समासः भवति, तस्य उदाहरणम् इदानीं प्रचलति। तो कृष्णं श्रितसु, अत्र सूत्रार्थस्य संघटनं कुर्वन्तु। द्वितीयान्तं समर्थसुबन्तम् एतदस्ति। द्वितीयान्तं समर्थसुबन्तं श्रुतादि प्रकृतिकैः सह समस्यते। आम्, श्रुतादि प्रकृति अत्र अस्ति, श्रुत शब्दः अस्ति। अनेन सह समासे कृते, सः समासः तत्पुरुष समासः अत्र भवति। समासे कृते समासत्वात् प्रातिपदिक संज्ञा, प्रातिपदिकत्वात् विभक्तेः लुक्। तो कृष्ण श्रित इति स्थिते अस्याम् अवस्थायां पूर्व प्रयोगः कस्य भवेत्? तो यस्य उपसर्जन संज्ञा तस्यैव पूर्व प्रयोगः। उपसर्जन संज्ञा विधायकं सूत्रं किम्? सूत्रार्थः अस्ति समास विधायक शास्त्रे यत् पदं प्रथमा निर्दिष्टं। कृष्णश्रित इत्यत्र समास विधायकं शास्त्रं वर्तते द्वितीयाश्रितातीत इति शास्त्रम्। अस्मिन् सूत्रे प्रथमा अत्र अस्ति। अत्र तु समस्तं पदं वर्तते आपन्नयि इति तृतीयान्तं बहुवचनं। किं भो? समास शास्त्रे प्रथमा निर्दिष्टं पदं द्वितीया इति पदं। तो द्वितीया इत्यनेन निर्दिष्टः अर्थात द्वितीया इति पदेन बोध्यः वर्तते लक्ष्ये कृष्णम् इति। अतः अत्र कृष्ण शब्दस्यैव पूर्व प्रयोगः भविष्यति इति अस्माभिः निश्चितम्। सर्वत्रापि यस्य उपसर्जन संज्ञा कथं निश्चेतव्या? सूत्रे भवन्तः आदौ पश्यन्तु। प्रथमा निर्दिष्टं पदं कुत्रापि अस्ति वा? तेन निर्दिष्टं लक्ष्ये यदस्ति तस्यैव उपसर्जन संज्ञा भवति। तो इदानीं किम् आगतम्? अस्य उपसर्जन संज्ञा, अस्यैव पूर्व प्रयोगः अत्र भवति। तदा कृष्ण श्रित समासे कृते इदानीं समासः पूर्व प्रयोगः अपि जातः। पूर्व प्रयोगे जाते कृष्णश्रित एवं लेखनीयम्। कृष्णश्रित इति स्थिते अत्र प्रातिपदिकत्वात् प्रथमा विभक्तिः इत्युक्ते सु। तत्पुरुष समासस्य अव्यय संज्ञा तु न भवति, यथा अव्ययीभाव समासस्य अव्यय संज्ञा भवति। अतः अत्र अव्ययदाप्सुपा इति सूत्रं न प्रवर्तते। अत्र तु समासत्वात् प्रातिपदिक संज्ञा, प्रातिपदिकत्वात् विभक्तेः उत्पत्ति। श्रुत शब्दः पुल्लिङ्गे अस्ति, अतः अत्र सुविभक्तिः। तस्य सकारस्य ऋत्व विसर्गे कृते कृष्णश्रितः। महोदय, श्रित शब्दः भिन्नः अस्ति, आश्रितः इति शब्दः भिन्नः। अत्र तु कृष्णश्रितः इति प्रयोगः। बाबूराम सक्सेना, अस्मिन् बाबूराम सक्सेना महोदयेन व्याकरणस्य एकं पुस्तकं लिखितं वर्तते। टीजीटी मध्ये
उत्तरप्रदेशे इदं पुस्तकं प्रचलति। तत्र कृष्ण आश्रितः इत्यपि विग्रहवाक्यं दृश्यते। अस्तु तथा अत्र तु यदि द्वितीयाश्रित अत्र कोऽपि समस्तं पठति चेत् तदा तु आश्रित शब्देन साकं समासः अस्ति, परन्तु अत्र तु विभज्य पठितं वर्तते द्वितीया इति पदम्। अतः कृष्णश्रितः इति उदाहरणं। द्वितीयम् उदाहरणं भवन्तः पश्यन्तु, दुःखातीतः। अरे अत्र विसर्गः अपि पश्चात् देयः। दुःखातीतः अत्र किमस्ति? दुःखम् अतीतः इति अस्य लौकिक विग्रहः। अत्र तु विग्रहकरणं सामान्यं वर्तते, सरलम् अस्ति। दुःखम् अतीतः अत्र द्वितीया अस्ति, तो दुःखम् अतीतषु समासत्वात् प्राकृत संज्ञा विभक्तेः लुक् तदा दुःख अतीत दुःखम् आसीत्, अतः दुःख इत्यस्य उपसर्जन संज्ञा। तस्यैव पूर्व प्रयोगे कृते दुःख अतीत सवर्ण दीर्घे दुःखातीत समासत्वात् पुनः प्राकृतिक संज्ञायां सुविभक्ति दुःखातीतः इति रूपम्। इदानीम् अतीत शब्दस्यापि उदाहरणम् आगतम्। अग्रे किं लिखितम्? इत्यादि। दुःखातीतः अग्रे किमपि अस्ति मूले? इत्यादि अस्ति। अत्र मन्ये इत्यादि इति नास्ति, किन्तु अहं जानामि अस्ति, अतः मया उक्तम्। अत्र नास्ति का चिन्ता। मूले तत्र भवतः पार्श्वे यानि पुस्तकानि सन्ति तत्र तु अस्ति एव। तो इत्यादि पदेन किं किम् अस्ति? पतित शब्देन सह समासः। पतित तस्य उदाहरणं किम्? पतित शब्देन साकं समासः तस्य उदाहरणं कूपं पतितः इति कूपपतितः। गत शब्देन साकं उदाहरणं किम् अस्ति? ग्रामं गतः इति ग्रामगतः। अग्रे अस्तु। तदा इत्यादि पदेन यानि उदाहरणानि अवशिष्टानि सन्ति टीकायां तानि उदाहरणानि लिखितानि भवन्तः दृष्ट्वा आनयन्तु। तथैव आनयन्ति इत्युक्ते लिखित्वा सिद्धि कथं भवति इति। अथ च अत्रैव वार्तिकमपि अस्ति गम्यादीनाम् उपसंख्यानम्। अस्मिन् वार्तिक विषयेपि भवद्भिः लिखित्वा आनेतव्यम्। किं गम्यादीनाम् उपसंख्यानम् इत्युक्ते गम्यादि केचन शब्दाः सन्ति, तो तत्र अपि द्वितीया समासः भवति, इत्युक्ते द्वितीया तत्पुरुष समासः भवति। यथा ग्रामगमी इति उदाहरणम्। अस्य लौकिकं विग्रहवाक्यं भवति ग्रामं गमी। ग्रामं गमी अत्र ग्रामपदोत्तर या अम् विभक्तिः समासत्वात् तस्य लुक् भवति, तो ग्रामगमी इति रूपं सिद्ध्यति। अन्नं बुभुक्षु इति अन्न बुभुक्षु इति रूपं सिद्ध्यति। तो अतीव सरलानि उदाहरणानि सन्ति, अतः भवन्तः लिखित्वा आनयन्तु।